ॐ श्रीपरमात्मने नमः। श्रीमत्सुकृतीन्द्रतीर्थगुरुभ्यो नमः। श्रीसुकृतीन्द्रतीर्थस्तोत्रम्। पूज्याय सुकृतीन्द्राय सत्त्वसंशुद्धचेतसे सुज्ञाय सुविचाराय योगिने ज्ञानिने नमः। वेदव्यासपदाम्भोज मधुपाय तपस्विने क्षान्त्याजिदारिसङ्घाय सत्यधर्मरताय च स्थितप्रज्ञाय शान्ताय सज्जनानन्ददायिने श्रीरामार्चनपूताय प्रपन्नार्तिविनाशिने। माध्ववैष्णवसिद्धान्त बोधाचरणधर्मिणे स्मेराननाय गुरवे धरादेवार्चिताङ्घ्रये। द्वैतसिद्धान्तदुग्धाब्धि चन्द्रायामिव तेजसे वरदेन्द्रकराब्जोऽथ सुकृतीन्द्राय ते नमः। गोश्रीपुरगदं रम्यं वेङ्कटेशालयं महत् स्वशिष्यजनतायत्तं कृतं राज्ञोऽधिकारतः। येन तस्मै भक्तजनोद्धारदीक्षाय योगिने यतीन्द्राय मनोज्ञाय राजराजार्चिताङ्घ्रये। प्रणतार्तिविनाशाय ज्ञानदात्रे गुणाब्धये धर्मनिष्ठाय सुज्ञान निधये गुरवे नमः। सुकृतीन्द्रयतीन्द्राणां स्तुतिः सर्वाघनाशिनी निर्मिता पद्मनाभेन कामिदार्थप्रदा शुभा। इति श्रीसुकृतीन्द्राष्टकं सम्पूर्णम्।